मधुत्सवदिदृक्षाच मधुत्सवकृतिस्तथा जायते यस्य नियतं स्वभावादेव मूधर भूधर उच्चैर्गायंश्च नामानि ममैव खलु नृत्यति अहंकारादिरहितो देहतादात्म्यवर्जितः प्रारब्धेन यथा यच्च क्रियते तथा भवेत् न मे चिन्तास्ति तत्रापि देहसंरक्षणादिषु इति भक्तिस्तु या प्रोक्ता परा भक्तिस्तु सा स्मृता यस्यां देव्यतिरिक्तं तु न किञ्चिदपि भाव्यते इत्थं जाता परा भक्तिर्यस्य भूधरतत्त्वतः तदैव तस्य चिन्मात्रे मद्रूपे विलयो भवेत् भक्तिस्तु या पराकाष्ठा सैव ज्ञानं प्रकीर्तितं वैराग्यस्य च सीमा सा ज्ञाने तदोभयं यतः भक्तौ कृतायां यस्यापि प्रारब्धवशतो नघ न जायते मम ज्ञानं मणिद्वीपं स गच्छति तत्र गत्वा किलान् भोगान् निच्छन्नपि चर्चति तदन्ते मम चिद्रूपज्ञानं सम्यक् भवेन्नग तेन मुक्त सदैवस्याज्ञानान्मुक्तिर्न चान्यथा इहैव यस्य ज्ञानं स्यात् धृग्गतप्रत्यगात्मनः मम संवेत् परतनोस्तस्य प्राणा व्रजन्ति न ब्रह्मैव संस्तदाप्नोति ब्रह्मैव ब्रह्मवेदयः कण्टचामीकरसमम् अज्ञानत्तु तिरोहितं ज्ञानादज्ञाननाशेन लब्धमेव हि लभ्यते विदिता विदिता धन्यन्न गोत्तम वपोर्मम यता दर्शे हतात्मनि यता जले तथा पितृलोके छाया तपौ यथा स्वच्छौ विविक्तौ तद्वदेव हि मम लोके भवे ज्ञानम् द्वैतभावविवर्जितं यस्तु वैराग्यवाणेव ज्ञानहीनो म्रियेत चेत् ब्रह्मलोके वसेन्नित्यं यावत्कल्पं ततः परं शुचीनां श्रीमतां येहे भवेत्तस्य जनि पुनः करोति साधनं पश्चात् ततो ज्ञानं हि जायते अनेकजन्मभिराजन् ज्ञानं स्यान्नैकजन्मना ततः सर्वप्रयत्नेन ज्ञानार्थं यत्नमाश्रयेत् नो चेन्महान् विनाशस्य जन्मैतदुर्लभं पुनः तत्रापि प्रथमे वर्णे वेदप्राप्तिश्च दुर्लभा समाधिषट्कसम्पत्तिर्योगसिद्धिस्तथैव च तथोत्तमगुरुप्राप्तिः सर्वमेवात्र दुर्लभम् तथेन्द्रियाणां पटुताः
संस्कृतत्वं तनुस्तथा अनेक जन्म पुण्यैस्तु मोक्षेच्छा जायते ततः साधने सफलेऽप्येवं जायमानेऽपि यो नरः ज्ञानार्थं नैव जयते तस्य जन्म निरर्थकम्। तस्माद्राजन् यथाशक्त्या ज्ञानार्थं यत्नमाश्रयेत् पदे पदेष्वमेधस्य फलमाप्नोति निश्चितम्। घृतमिव पयसि निगूढं भूते भूते च वसति विज्ञानं। सततं मन्तयितव्यं मनसा मन्थानभूतेन। ज्ञानं लब्ध्वा कृतार्थः स्यादिति वेदान्तडिण्डिमः। सर्वमुक्तं समासेन किं भूय श्रोतुमिच्छसि। इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां सप्तमस्कन्धे देवीगीतायां भक्तिमहिमवर्णनं नाम सप्तत्रिंशोऽध्यायः। अथाष्टत्रिंशोऽध्यायः। हिमालय उवाच कति स्थानानि देवेशि द्रष्ट्व्यानि द्रष्टव्यानि महीतले मुख्यानि च पवित्राणि देवि प्रियतमानि च व्रतान्यपि तथा यानि तुष्टितान्युत्सवा अपि तत्सर्वं वद मे मातः कृतकृत्यो यतो नरः। देवी उवाच सर्वं दृश्यं मम स्थानं सर्वे काला व्रतात्मकाः उत्सवा सर्वकालेषु यतोऽहं सर्वरूपिणी। तथापि भक्तवात्सल्यात् किञ्चित् किञ्चिद् योच्यते। शृणोष्वावहितो भूत्वा नगराजवचो मम।